सुवराशीषते श्री चन्द्रे सुवराशीषते श्री देवराजगुरौ शेषेषु गृहेषु यथा राशिस्थान् स्थितेषु तत्सु एवं ग्रहगुणगणविशेषण विशिष्टाय शुभवेलाय शुभपुण्यतिथौ गोत्रः ममात्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल प्राप्त्यार्थं भगवती मा गंगा कृपा प्रसाद पुण्यफल प्राप्त्यार्थं गंगोत्री सेवा समिति तत्र दाण्डसासमेत घट्टे पंचब्राह्मण द्वारा गंगा महाआरती पूर्वकं गंगा महापूजनं कर्मे अद्य अहं करिष्ये। तन्मे मनः शिव संकल्पमस्तु। हाथ जोड़कर भगवान गणेश, माता गौरी का ध्यान करिएगा। ओम मंगलानां गणपति गुं हवामहे, प्रियाणां त्वा प्रियपति गुं हवामहे, निधीनां त्वा निधिपति गुं हवामहे। वसो मम आहम जानि गर्भधाम, त्वं जासि गर्भधाम। अम्बे अम्बिके अम्बालिके नमानयति कश्चन। शुभद्रिकां काम्पीलवासिनीं भगवती गणेश गौरी देवताभ्यो नमः। ध्यायेद्यनं समर्पयामि। पाद्योपाद्यं।